ओम श्री गणेशाय नमः। अथ श्री शुक्रकवचम्। मृणालकुन्देन्दुसयोजसुप्रभं पीताम्बरं प्रस्तुतमक्षमालिनं। नेत्रे दैत्यगुरुः पातु, श्रोत्रे मे चन्दनयुतिः। पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः। जिह्वा मे शोषणः पातु, कंठं श्रीकण्ठभक्तिमान्। भुजो तेजो निधिः पातु, कुक्षिं पातु मनोव्रजः। नाभिं भृगसुतः पातु, मध्यं पातु महीप्रियः। कटिं मे पातु विश्वात्मा, उरु मे सुरपूजितः। जानो जाड्यहरः पातु, जङ्घे ज्ञानवताम्बरः। गुल्फो गुणनिधिः पातु, पातु पादो वराम्बरः। सर्वाङ्गानि मे पातु, स्वर्णमाला परिष्कृतः। य इदं कवचं दिव्यं पठति श्रद्धयान्वितः। न तस्य जायते पीडा, भार्गवस्य प्रसादतः। नमस्ते भार्गवः श्रेष्ठ, देवदानवपूजितः। वृष्टिरोधप्रकृते च वृष्टिकर्ते नमो नमः। देवयानी पितस्तुभ्यं वेदाङ्गपारगः। परेण तपसा शुद्ध शङ्करो लोकशङ्करः। प्राप्तो विद्यां जीवनाख्यां, तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेदसे। तारामण्डलमध्यस्थ स्वभासा भसिताम्बरः। यस्योदये जगत्सर्वं मङ्गलार्हं भवेदिह। अस्तं याते अरिष्टं स्यात्, तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणाप्रपीडितान्। विद्यया जीववशुक्रो, नमस्ते भृगुनन्दन। ययाति गुरवे तुभ्यं, नमस्ते कविनन्दन। बलिराज्यप्रदो जीवस्, तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं, पूर्वं गीर्वाणवन्दितं। जीवपुत्राय यो विद्यां प्रादात्, तस्मै नमो नमः। नमः शुक्राय काव्याय, भृगुपुत्राय धीमहि। नमः कारणरूपाय, नमस्ते कारणात्मने। स्तवराजमिदं पुण्यं भार्गवस्य महात्मनः। यः पठेत् शृणुयाद् वापि, लभते वाञ्छितं फलम्। पुत्रकामो लभेत् पुत्रान्, श्रीकामो लभेत् श्रियं। राज्यकामो लभेत् राज्यं, स्त्रीकामः स्त्रिमुत्तमाम्। भृगुवारे प्रयत्नेन पठितव्यं समाहिते। अन्यवारे तु होरायां, पूजयेत् भृगुनन्दनं। रोगार्तो मुच्यते रोगात्, भयार्तो मुच्यते भयात्। यद्यत् प्रार्थयते वस्तु, तत्तत् प्राप्नोति सर्वदा। प्रातः काले प्रकृतव्या भृगुपूजा प्रयत्नतः। सर्वपाप विनिर्मुक्तः, प्राप्नुयात् शिवसन्निधिः। लालकुन्देन्दुसयोजसुप्रभं पीताम्बरं प्रस्तुतमक्षमालिनं। नेत्रे दैत्यगुरुः पातु, श्रोत्रे मे चन्दनयुतिः। पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः। जिह्वा मे शोषणः पातु, कंठं श्रीकण्ठभक्तिमान्। भुजो तेजो निधिः पातु, कुक्षिं पातु मनोव्रजः। नाभिं भृगसुतः पातु, मध्यं पातु महीप्रियः। कटिं मे पातु विश्वात्मा, उरु मे सुरपूजितः। जानो जाड्यहरः पातु, जङ्घे ज्ञानवताम्बरः।
गुल्फो गुणनिधिः पातु पातु पादोवराम्बरः। सर्वाङ्गानि मे पातु स्वर्णमाला परिष्कृतः। य इदं कवचं दिव्यं पठति श्रद्धयान्वितः। न तस्य जायते पीडा भार्गवस्य प्रसादतः। नमस्ते भार्गवः श्रेष्ठ देवदानवपूजित। वृष्टिरोध प्रकृते च वृष्टिकर्ते नमो नमः। देवयानी पितस्तुभ्यं वेद वेदांगपारगः। परेण तपसा शुद्ध शंकरो लोकशंकरः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेदसे। तारामण्डलमध्यस्थ स्वभासा भसिताम्बरः। यस्योदये जगत्सर्वं मङ्गलार्हं भवेदिह। अस्तं याते अरिष्टं स्यात् तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणा प्रपीडितान् विद्यया जीववत्शुक्रो नमस्ते भृगुनन्दन। ययाति गुरवे तुभ्यं नमस्ते कविनन्दन। बलिराज्यप्रदो जीवस् तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वं गीर्वाणवन्दितं। जीवपुत्राय यो विद्यां प्रादात् तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। स्तवराजमिदं पुण्यं भार्गवस्य महात्मनः। यः पठेत् शृणुयाद् वापि लभते वाञ्छितं फलम्। पुत्रकामो लभेत् पुत्रान् श्रीकामो लभेत् श्रियं। राज्यकामो लभेत् राज्यं स्त्रीकामः स्त्रिमुत्तमाम्। भृगुवारे प्रयत्नेन पठितव्यं समाहिते। अन्यवारे तु होरायां पूजयेत् भृगुनन्दनं। रोगार्तो मुच्यते रोगात् भयार्तो मुच्यते भयात्। यद्यत् प्रार्थयते वस्तु तत्तत् प्राप्नोति सर्वदा। प्रातः काले प्रकृतव्या भृगुपूजा प्रयत्नतः। सर्वपाप विनिर्मुक्तः प्राप्नुयात् शिवसन्निधिः। लालकुन्देन्दुसयोजसुप्रभं पीताम्बरं प्रस्तुतमक्षमालिनं। नेत्रे दैत्यगुरुः पातु श्रोत्रे मे चन्दनयुतिः। पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः। जिह्वा मे शोषणः पातु कण्ठं श्रीकण्ठभक्तिमान्। भुजो तेजो निधिः पातु कुक्षिं पातु मनोव्रजः। नाभिं भृगसुतः पातु मध्यं पातु महीप्रियः। कटिं मे पातु विश्वात्मा उरु मे सुरपूजितः। जानो जाड्यहरः पातु जङ्घे ज्ञानवताम्बरः। गुल्फो गुणनिधिः पातु पातु पादोवराम्बरः। सर्वाङ्गानि मे पातु स्वर्णमाला परिष्कृतः। य इदं कवचं दिव्यं पठति श्रद्धयान्वितः। न तस्य जायते पीडा भार्गवस्य प्रसादतः। नमस्ते भार्गवः श्रेष्ठ देवदानवपूजित। वृष्टिरोध प्रकृते च वृष्टिकर्ते नमो नमः। देवयानी पितस्तुभ्यं वेद वेदांगपारगः। परेण तपसा शुद्ध शंकरो लोकशंकरः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेदसे।
तारामण्डलमध्यस्थ स्वभासा भसिताम्बरः यस्योदये जगत्सर्वं मङ्गलार्हं भवेदिह अस्तं याते अरिष्टं स्यात् तस्मै मङ्गलरूपिणे त्रिपुरावासिनो दैत्यान् शिवबाणाप्रपीडितान् विद्यया जीववत्शुक्रो नमस्ते भृगुनन्दन ययाति गुरवे तुभ्यं नमस्ते कविनन्दन बलिराज्यप्रदो जीवस्तस्मै जीवात्मने नमः भार्गवाय नमस्तुभ्यं पूर्वं गीर्वाणवन्दितं जीवपुत्राय यो विद्यां प्रादात् तस्मै नमो नमः नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने स्तवराजमिदं पुण्यं भार्गवस्य महात्मनः यः पठेत् शृणुयात् वापि लभते वाञ्छितं फलम् पुत्रकामो लभेत् पुत्रान् श्रीकामो लभेत् श्रियं राज्यकामो लभेत् राज्यं स्त्रीकामः स्त्रिमुत्तमाम् भृगुवारे प्रयत्नेन पठितव्यं समाहिते अन्यवारे तु होरायां पूजयेत् भृगुनन्दनं रोगार्तो मुच्यते रोगात् भयार्तो मुच्यते भयात् यद्यत् प्रार्थयते वस्तु तत्तत् प्राप्नोति सर्वदा प्रातः काले प्रकृतव्या भृगुपूजा प्रयत्नतः सर्वपाप विनिर्मुक्तः प्राप्नुयात् शिवसन्निधिः लालकुन्देन्दुसयोजसुप्रभं पीताम्बरं प्रस्तुतमक्षमालिनं नेत्रे दैत्यगुरुः पातु श्रोत्रे मे चन्दनयुतिः पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः जिह्वा मे शोषणः पातु कण्ठं श्रीकण्ठभक्तिमान् भुजो तेजो निधिः पातु कुक्षिं पातु मनोव्रजः नाभिं भृगसुतः पातु मध्यं पातु महीप्रियः कटिं मे पातु विश्वात्मा उरु मे सुरपूजितः जानो जाड्यहरः पातु जङ्घे ज्ञानवताम्बरः गुल्फो गुणनिधिः पातु पातु पादो वराम्बरः सर्वाङ्गानि मे पातु स्वर्णमाला परिष्कृतः य इदं कवचं दिव्यं पठति श्रद्धयान्वितः न तस्य जायते पीडा भार्गवस्य प्रसादतः नमस्ते भार्गवः श्रेष्ठ देवदानवपूजित वृष्टिरोधप्रकृते च वृष्टिकर्ते नमो नमः देवयानी पितस्तुभ्यं वेदाङ्गपारगः परेण तपसा शुद्ध शङ्करो लोकशङ्करः प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः नमस्तस्मै भगवते भृगुपुत्राय वेदसे तारामण्डलमध्यस्थ स्वभासा भसिताम्बरः यस्योदये जगत्सर्वं मङ्गलार्हं भवेदिह अस्तं याते अरिष्टं स्यात् तस्मै मङ्गलरूपिणे त्रिपुरावासिनो दैत्यान् शिवबाणाप्रपीडितान् विद्यया जीववत्शुक्रो नमस्ते भृगुनन्दन ययाति गुरवे तुभ्यं नमस्ते कविनन्दन बलिराज्यप्रदो जीवस्तस्मै जीवात्मने नमः भार्गवाय नमस्तुभ्यं पूर्वं गीर्वाणवन्दितं जीवपुत्राय यो विद्यां प्रादात् तस्मै नमो नमः नमः शुक्राय काव्याय
भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। स्तवराजमिदं पुण्यं भार्गवस्य महात्मनः यः पठेत् शृणुयात् वापि लभते वाञ्छितं फलम्। पुत्रकामो लभेत् पुत्रान्, श्रीकामो लभेत् श्रियम्, राज्यकामो लभेत् राज्यम्, स्त्रीकामः स्त्रिमुत्तमाम्। भृगुवारे प्रयत्नेन पठितव्यं समाहिते, अन्यवारे तु होरायां पूजयेत् भृगुनन्दनम्। रोगार्तो मुच्यते रोगात्, भयार्तो मुच्यते भयात्, यद्यत् प्रार्थयते वस्तु तत्तत् प्राप्नोति सर्वदा। प्रातः काले प्रकृतव्या भृगुपूजा प्रयत्नतः, सर्वपाप विनिर्मुक्तः प्राप्नुयात् शिवसन्निधिः। लालकुन्देन्दुसयोजसुप्रभं पीताम्बरं प्रस्तुतमक्षमालिनं। नेत्रे दैत्यगुरुः पातु, श्रोत्रे मे चन्दनयुतिः। पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः। जिह्वा मे शोषणः पातु, कण्ठं श्रीकण्ठभक्तिमान्। भुजो तेजो निधिः पातु, कुक्षिं पातु मनोव्रजः। नाभिं भृगसुतः पातु, मध्यं पातु महीप्रियः। कटिं मे पातु विश्वात्मा, उरु मे सुरपूजितः। जानो जाड्यहरः पातु, जङ्घे ज्ञानवताम्बरः। गुल्फो गुणनिधिः पातु, पातु पादो वराम्बरः। सर्वाङ्गानि मे पातु, स्वर्णमाला परिष्कृतः। य इदं कवचं दिव्यं पठति श्रद्धयान्वितः। न तस्य जायते पीडा भार्गवस्य प्रसादतः। नमस्ते भार्गवः श्रेष्ठ, देवदानवपूजित। वृष्टिरोधप्रकृते च वृष्टिकर्ते नमो नमः। देवयानी पितस्तुभ्यं वेदाङ्गपारगः। परेण तपसा शुद्ध शङ्करो लोकशङ्करः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेदसे। तारामण्डलमध्यस्थ स्वभासा भसिताम्बरः। यस्योदये जगत्सर्वं मङ्गलार्हं भवेदिह। अस्तं याते अरिष्टं स्यात् तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणाप्रपीडितान्। विद्यया जीववशुक्रो नमस्ते भृगुनन्दन। ययाति गुरवे तुभ्यं नमस्ते कविनन्दन। बलिराज्यप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वं गीर्वाणवन्दितं। जीवपुत्राय यो विद्यां प्रादात् तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने। स्तवराजमिदं पुण्यं भार्गवस्य महात्मनः यः पठेत् शृणुयात् वापि लभते वाञ्छितं फलम्। पुत्रकामो लभेत् पुत्रान्, श्रीकामो लभेत् श्रियम्, राज्यकामो लभेत् राज्यम्, स्त्रीकामः स्त्रिमुत्तमाम्। भृगुवारे प्रयत्नेन पठितव्यं समाहिते, अन्यवारे तु होरायां पूजयेत् भृगुनन्दनम्। रोगार्तो मुच्यते रोगात्, भयार्तो मुच्यते भयात्। यद्यत् प्रार्थयते वस्तु तत्तत् प्राप्नोति सर्वदा। प्रातः काले प्रकृतव्या भृगुपूजा प्रयत्नतः,
सर्व पाप विनिर्मुक्त प्राप्नुयात् शिव सन्निधि। लाल कुंदेन्दु सयोज सुप्रभं पीतांबरं प्रस्तुतमक्षमालिनं नेत्रे दैत्य गुरुः पातु श्रोत्रे मे चन्दनयुतिः पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः जिह्वा मे शोषणः पातु कंठं श्रीकण्ठभक्तिमान् भुजो तेजो निधिः पातु कुक्षिं पातु मनोव्रजः नाभिं भृगसुतः पातु मध्यं पातु महीप्रियः कटिं मे पातु विश्वात्मा उरु मे सुरपूजितः जानो जाड्यहरः पातु जङ्घे ज्ञानवताम्बरः गुल्फो गुणनिधिः पातु पातु पादोवराम्बरः सर्वाङ्गानि मे पातु स्वर्णमाला परिष्कृतः य इदं कवचं दिव्यं पठति श्रद्धयान्वितः न तस्य जायते पीडा भार्गवस्य प्रसादतः नमस्ते भार्गवः श्रेष्ठ देवदानवपूजित वृष्टिरोध प्रकृते च वृष्टिकर्ते नमो नमः देवयानी पितस्तुभ्यं वेद वेदांगपारगः परेण तपसा शुद्ध शंकरो लोकशंकरः प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः नमस्तस्मै भगवते भृगुपुत्राय वेदसे तारामण्डलमध्यस्थ स्वभासा भसिताम्बरः यस्योदये जगत्सर्वं मङ्गलार्हं भवेदिह अस्तं याते अरिष्टं स्यात् तस्मै मङ्गलरूपिणे त्रिपुरावासिनो दैत्यान् शिवबाणाप्रपीडितान् विद्यया जीववशुक्रो नमस्ते भृगुनन्दन ययाति गुरवे तुभ्यं नमस्ते कविनन्दन बलिराज्यप्रदो जीवस्तस्मै जीवात्मने नमः भार्गवाय नमस्तुभ्यं पूर्वं गीर्वाणवन्दितं जीवपुत्राय यो विद्यां प्रादात् तस्मै नमो नमः नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने स्तवराजमिदं पुण्यं भार्गवस्य महात्मनः यः पठेत् शृणुयात् वापि लभते वाञ्छितं फलम् पुत्रकामो लभेत् पुत्रान् श्रीकामो लभेत् श्रियं राज्यकामो लभेत् राज्यं स्त्रीकामः स्त्रीमुत्तमाम् भृगुवारे प्रयत्नेन पठितव्यं समाहिते अन्यवारे तु होरायां पूजयेत् भृगुनन्दनं रोगार्तो मुच्यते रोगात् भयार्तो मुच्यते भयात् यद्यत् प्रार्थयते वस्तु तत्तत् प्राप्नोति सर्वदा प्रातः काले प्रकृतव्या भृगुपूजा प्रयत्नतः सर्वपाप विनिर्मुक्त प्राप्नुयात् शिव सन्निधिः।